अथ अष्टाविंशतितमं दशकम्। अमृतमथने कालकूटात्युत्पत्तिवर्णनम्। लक्ष्मीस्वयंवरवर्णनम्। अमृतोत्पत्तिवर्णनं च। गरलं तरलानलं पुरस्तात् जलधेरुद्विजकालकालकूटम्। अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम्। विमत्तत्सु सुरासुरेषु जाता सुरभिस्तां ऋषिशून्यधास्त्रिधामन्। हयरत्नमभूदद्धे परध्नं द्युतरुश्चाप्सरसः सुरेषु तानि। जगदीश भवत्परा तदानि कमनीया कमला बभूव देवी। अमलामवलोक्य या विलोलः सकलोऽपि स्पृहयां बभूव लोकः। त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिका व्यतारेत्। सकलोपहृदाभिषेचनीयैः ऋषयस्तां कीर्भिरभ्यषिञ्चन्। अभिषेकजलानुपाति मुग्धत्वद पाङ्गैरवभूषिताङ्गवल्लीं। मणिकुण्डलपीतचेलहारप्रमुखैस्तां मरादयोन्वभूषन्। वर्णस्रजमातभृङ्गनादां ददती सा कुचकुम्भमन्दयाना। पदशिञ्जितमञ्जुनुपुरा त्वां कलितौ व्रीलविलासमाससाद। गिरिशद्रुहिणादि सर्वदेवान् गुणभाज्योऽप्यविमुक्तदोषलेशान्। अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला। उरसा तरसा ममानितैनां भुवनानां जननीमनन्यभावां। त्वदुरो विलसत्तदीक्षणश्रीपरिवृष्ट्या परिपुष्टमास विश्वम्। अतिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात्। तमसः पदवीमदास्त्वमेनामतिसम्माननया महासुरेभ्यः। तरुणां पुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः। अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं करमारुतालयेश। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ अष्टाविंशं दशकम्। अमृतमदने कालकूटात्युत्पत्तिवर्णनम्। लक्ष्मी स्वयंवरवर्णनम्। अमृतोत्पत्तिवर्णनं च। करलं तरलाननं पुरस्तात् जलतेरुद्विजकालकालकूटम्। अमरस्तुतिवातमोदनिघ्नक गिरितस्तन्निबबौ भवत्प्रियार्थम्। विमत्तत्सु सुरासुरेषु जाता सुरभिस्तां ऋषिशून्यदास्त्रिधामन्। अयरत्नमभूतते भरत्नं द्युदरुत् साप्सुरसः सुरेषु तानि। जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी। अमलामवलोक्य या विलोलः सकलोऽपि स्पृहयां बभूव लोकः। त्वयि तत्तहृते तदैव देव्यै त्रिदशेन्दरो मणिपीडिका व्यधारीत्। सकलोपहृताभिशेषणीयैः ऋषयस्तां श्रुतिकीर्तिरप्यषिञ्जन्। अभिषेकजलानुपादिमुग्धत् त्वदपाङ्गैरवभूषिताङ्गवल्लीम्।
मणिकुण्टलपीतशेलहारप्रमुखैस्ताममरादयोन् बभूषन् वरणस्रजमातभृगङ्गनाथां ददती सा कुसकुम्भमध्ययाना पदशिञ्चितमञ्जुनूपुरा त्वां कलिव्रीलविलासमाससाद गिरीशतृहिणाति सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृञ्च सतैव सर्वरम्ये निहिता त्वय्ययान निहिता त्वय्यनयापि दिव्यमाला पुरसा तरसा ममानितैनां भुवनानां जननीमनन्यभावाम् त्वदुरे विलसत्ततीक्ष्णश्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अतिमोगनविप्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमता त्वमेनाम् अधिसम्माननया मगासुरेभ्यः तरुणाम्बुधसुन्दरस्तदा त्वन् ननु धन्वन्तरिरुद्धितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिदं हरमारुतालयेश नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते। अथ अष्टाविंशतितमं दशकम् अमृतमथने कालकूटाद्युत्पत्तिवर्णनम् लक्ष्मीस्वयंवरं वर्णनम् अमृतोत्पत्तिवर्णनं च गरलन्तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तप्तन्निपपौ भवत्प्रियार्थम् विमथस्तु सुरासुरेषु जाता सुरभिस्तामृषिषुष्ण्यग्धास्त्रिधामन् हयरत्नमभूदथेभरत्नम् द्युतरुश्चाप्यसरः तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य यां विलोलः सकलोऽपि स्पृहायम्बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगर्भिरभ्यषिञ्चन् त्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहारप्रमुखैस्ताममरादयोन्बभूषन् वरणस्रजमात्तद्भृङ्गनादां दधती सा कुचकुम्भमन्दयाना पदशिञ्चति मञ्जुनूपुरा त्वां कलितव्रीलविलासमाससाद गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला उरसा तरसा ममानिथैनां भुवनानञ्जननीमनन्यभावां त्वदुरो विलसत्तदीक्षणश्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः तरुणाबुधसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हरमारुतालयेश श्री नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते